श्रीबटुकभैरवस्तवराजः कैलासशिखरासीनं देवदेवं जगद्गुरुं शङ्करं परिपप्रच्छ पार्वती परमेश्वरं। श्रीपार्वती उवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रगमादिषु आपदुद्वारणं मन्त्रं सर्वसिद्धिप्रदं नृणां सर्वेषां चैव भूतानां हितार्थं वाञ्छितं मया विशेषतस्तु राज्ञां वै शान्तिपुष्टिप्रसादनम् अङ्गन्यासकरन्यास बीजन्याससमन्वितं वक्तुमर्हसि देवेश मम हर्ष विवर्धनं। श्रीभगवान् उवाच शृणुदेवी महामन्त्रमातदुद्धारहेतुकं सर्वदुःखप्रशमनं सर्वशत्रुनिबर्हणम् अपस्मारादिरोगाणां ज्वरादीनां विशेषतः नाशनं स्मृतिमात्रेण मन्त्रराजमिमं प्रिये ग्रहराजभयानां च नाशनं सुखवर्धनं स्नेहादक्षामि ते मन्त्रं सर्वसारमिमं प्रिये सर्वकामार्थदं मन्त्रं राजभोगप्रदं नृणां प्रणवं पूर्वमुच्चार्य देवी प्रणवमुद्वरेत् बटुकायेति वै पश्चादापदुद्वारणाय च कुरुद्वयं ततः पश्चात् बटुकाय पुनः क्षिपेत् देवी प्रणवम् उद्धृत्य मन्त्रराजमिमं प्रिये मन्त्रोद्वारमिमं देवी त्रैलोक्यस्यापि दुर्लभम् अप्रकाशमिमं मन्त्रं सर्वशक्तिसमन्वितं स्मरणादेव मन्त्रस्य भूतप्रेतपिशाचकाः विद्रवन्ति भयार्ता वैकालरुद्रादिव प्रजाः पठेद्वा पाठयेद्वापि पूजयेद्वापि पुस्तकं नागृचौरभयं वापे ग्रहराजभयं तथा न च मारीभयं तस्य सर्वत्र सुखवान् भवेत् आयुरारोग्यम् ऐश्वर्यं पुत्रपौत्रादिसम्पदः भवन्ति सततं तस्य पुस्तकस्यापि पूजनात्। श्रीपार्वती उवाच य एष भैरवो न आपद्दुद्वारको मतः त्वया च कथितो देव भैरवः कल्प उत्तमः तस्य नाम सहस्राणि अयुतान्तर्बुधानि च सारमुद्धृत्य तेषां वै नामाष्टशतकं वद। श्रीभगवानुवाच यस्तु सङ्कीर्तयेदेतत् सर्वदुष्टनिबर्हणं सर्वान् कामान् आप्नोति साधकः सिद्धिमेव च। शृणुदेवी प्रवक्ष्यामि भैरवस्य महात्मनः आपतुद्वारकस्येह नामाष्टशतमुत्तमं सर्वपापहरं पुण्यं सर्वापविनिवारकं सर्वकामार्थदं देवी साधकानां सुखावहं देहाङ्गन्यसनं चैव पूर्वं कुर्यात् समाहितः भैरवं मूर्ध्नि विन्यस्य ललाटे भीमदर्शनम् अक्ष्णोर्भूताश्रयं न्यस्य वदने तीक्ष्णदर्शनं क्षेत्रपं कर्णयोर्मध्ये क्षेत्रपालं हृदि न्यसेत् क्षेत्रज्ञं नाभिदेशे च कट्यां सर्वागनाशनं त्रिनेत्रमूर्वेर्विन्यस्य जङ्घ्यो रक्तपाणिकं पादयोर्देवदेवेशं सर्वाङ्गे वटुकं न्यसेत् एवं न्यासविधिं कृत्वा तदनन्तरमुत्तमं नामाष्टशतकस्यापि छन्दोनुष्टबुधाह्यतं बृहदारण्यको नाम ऋषिश्च परिकीर्तितः देवता कथिता चेह सद्भिर्वटुकभैरवः धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। अष्टोत्तरशतनामस्तोत्रम् ओं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रधः क्षेत्रपालश्च क्षेत्रज्ञः क्षत्रियो विराट् श्मशानवासी मांसाशी कर्पराशि मकान्तकृत् रक्तपः प्राणपः सिद्धः सिद्धिदः सिद्धसेवितः करालः कालशमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचन शूलपाणिः खड्गपाणिः कङ्गाली धूम्रलोचनः अभिरुभैरवो भूतपो योगिनीपतिः धनदो धनहारी च धनपः प्रतिभावान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रा श्रीशिखी च त्रिलोकपात् त्रिवृत्तनयनो डिम्बः शान्तः शान्तजनप्रियः बटुको बटुकेशश्च
खड्वाङ्गवरधारकः भूताद्यज्जः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणिः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रिय बान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तमोमयः अष्टाधारः कलाधारः सर्पयुक्तः शशीशिखः भूधरो भूधराधीशो भूपतिर्भूधरात्मकः कंकालधारी मुंडी च व्यालयज्ञोपवीतवान् जम्भृणो मोहनस्तंभी मारणः चोबनस्तथा शुद्धनीलाञ्जनप्रख्यदेहो मुण्डविभूषितः बलिभूतात्मा कामी कामपराक्रमः सर्वापथारको दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनीवश क्रुद्धशी सर्वसिद्धिप्रदो वैद्यः प्रभ विष्णुः प्रभाववान् फलश्रुतिः अष्टोत्तरशतं नाम भैरवस्य महात्मनः मया ते कथितं देवी रहस्यं सर्वकामिकं य इदं पठति स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किंचन रोगेभ्यो भयं तथा न शत्रुभ्यो भयं किंचित् प्राप्नोति मानवः क्वचित् पातकानां भयं नैव पठेत् स्तोत्रमनन्यदीः मारी भये राजभये तथा चौराग्रिजे भये औत्पातिके महाघोरे यथा दुःखप्रदर्शिने बन्धने च तथा घोरे पठेत् स्तोत्रं समाहितः सर्वे प्रशमनं यान्ति भयात् भैरवकीर्तिनात् 11,000 तु पुरश्चरणमुच्यते त्रिसन्ध्यं यः पठेत् देवी संवत्सरमतन्द्रितः स सिद्धिं प्राप्नुयादिष्टां दुर्लभमपि मानुषः षण्मासान् भूमिकामस्तु स जत्वा लभते महीं राजा शत्रुविनाशाय जपेन्मासाष्टकं पुनः रात्रौ वारत्रयं चैव नाशयत्येव शास्त्रवान् जपेन्मात्रस्वयं मासत्रयं रात्रौ राजानां वशमानयेत् धनार्ती च सुतार्ती च दरार्ती च यस्तु मानवः पठेद्वारत्रयं यद्वा वारमेकं तथा निशि धनं पुत्रांस्तथा दारान् प्राप्नुयान्नात्र संशयः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत देवी सत्यं न संशयः यान् यान् समीहते कामांस्तां स्थानाप्नोति निश्चितम् अप्रकाशमिदं गुह्यं न देयं यस्य कस्यचित् सत्कुलीनाय शान्ताय रुजवे दम्भवर्जिते दद्यात् स्तोत्रमिदं पुण्यं सर्वकामफलप्रदं ध्यानं वक्ष्यामि देवस्य यथा ध्यात्वा पठे नरः ओं शुद्धस्फटिकसङ्काशं सहस्रादिव्यवर्चसम् अष्टबाहुं त्रिनयनं चतुर्बाहुं द्विबाहुकं भुजङ्गमेकलं देवमग्रेर्वर्णशिरोरुहं दिगम्बरं कुमारीशं बटुकाख्यं महाबलं खड्वाङ्गमसिपाशं च शूलं चैव तथा पुनः डमरुं च कपालं च वरदं भुजङ्गं तथा नीलजीमूतसङ्काशं नीलाञ्जनचयप्रभं द्रष्टाङ्करालवदनं नूपुराङ्गदभूषितम् आत्मवर्णसमोपेतसारमेयसमन्वितं ध्यात्वा जपेत् सुसंह्यष्टः सर्वान् कामानाप्नुयात् एतत् श्रुत्वा ततो देवी नामाष्टशतमुत्तमं भैरवाय प्रहष्टा भूत स्वयं चैव महेश्वरी इति श्रीविश्वसारोद्वारतन्त्रे आपतुद्धारकल्पे भैरवस्तवराजः समाप्तः।